चतुर्दशः सर्गः। अश्वमेधः। अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरंगमे सरव्याश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत। ऋष्यशृङ्गं पुरस्कृत्य कर्मचक्षुर्द्विजर्षभाः अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः कर्म कुर्वन्ति विधिवद्याजका वेदपारगाः। यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदन् द्विजाः चक्रुश्च विधिवत् सर्वमधिकं कर्मशास्त्रतः अभिपूज्य ततो हृष्टाः सर्वे चक्रुर्यथा विधि। प्रातः समनपूर्वाणि कर्माणि मुनिपुङ्गवाः ऐन्द्रश्च विधिवद्दत्तो राजा चाभिषुतो नगः माध्यं दिनं च सवनं प्रावर्तत यथा क्रमं तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा तथा ब्राह्मणपुङ्गवाः न चाहूतमभूत्तत्र स्खलितं वापि किञ्चन दृश्यते ब्रह्मवत्सर्वं क्षेमयुक्तं हि चक्रिरे न ते श्वः शुश्रान्तो वा क्षुधितो वापि दृश्यते नाविद्वान् ब्राह्मणस्तत्र नाशतानुचरस्तथा ब्राह्मणा भुञ्जते नित्यं नाथवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणा भुञ्जते तथा वृद्धाश्च व्याधिताश्चैव स्त्रियो बालास्तथैव च अनिशं भुञ्जमानानाञ्च तृप्तिरुपलभ्यते दीयतामन्नं वासांसि विविधानि च इति सञ्चोदितास्तत्र तथा चक्रुरनेकषः अन्नकूटाश्च बहवो दृश्यन्ते पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणास्तथा अन्नपानैः सुविहितास्तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत्स्वादु प्रशंसन्ति द्विजर्षभाः अहो तृप्तास्म भद्रन्त इति शुश्राव राघवः। स्वलङ्कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन् उपासते च तानन्ये सुमृष्टमणिकुण्डलाः कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुस्म वाग्मिनो धीराः परस्परजिगीषया दिवसे दिवसे तत्र संस्तरे कुशला द्विजाः सर्वकर्माणि चक्रुस्ते यथाशास्त्रं प्रचोदिताः नाषडङ्गविदत्रासीन्नाव्रतो न बहुश्रुतः सदस्यास्तस्य वैराग्न्यो नावादकुशला द्विजाः प्राप्तेयुपोच्छ्रये तस्मिन् षड्बैल्वाह्कादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे श्लेष्मातकामयस्त्वेको देवदारुमयास्तथा द्वावेव तत्र विहितौ बाहुव्यस्तपरिग्रहौ कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञको विदैः शोभार्थन्तस्य यज्ञस्य काञ्चनालङ्कृता भवन् एकविंशतियूपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिरेकैकं समलङ्कृताः विन्यस्ता विधिवत्सर्वं शिल्पिभिः सुकृता दृढाः अष्टाश्रया सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च पूजिताः सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः चितोऽग्निर्ब्राह्मणैस्तत्र कुशलैः शुल्बकर्मणि सचित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्तास्तत्र पशवस्ततुद्दिश्य दैवतम् उरगाः पक्षिणश्चैव यथाशास्त्रं प्रचोदिताः शामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋत्विग्भिः सर्वमेवैतन्नियुक्तं शास्त्रतस्तदा पशूनां त्रिशतं तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य च कौसल्या तं हयं तत्र परिचर्य समन्ततः कृपाणैर्विशशासैनं त्रिभिः परमया मुदा पतत्रिणा तदा सार्धं सुस्थितेन च चेतसा अवसद् रजनीमेकां कौसल्या धर्मकाम्यया होताध्वर्युः तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्या च वावातामपरान् तथा पतत्रिणस्तस्य वपामृद्धृत्य नियतेन्द्रियः ऋत्विक् परमसम्पन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायन् निर्णुदन् पापमात्मनः हायस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समन्त्राः षोडशर्त्विजः
प्लक्षशाखासो यज्ञानामन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भाग इष्यते त्रयोश्वमेधः सख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य प्रथमं परिकल्पितम् उक्थ्यं द्वितीयं सङ्ख्यातमतिरात्रं तथोत्तरं कारितास्तत्र बहवो विहिताः शास्त्रदर्शनात् ज्योतिष्टोमायुषी चैव मतिरात्रौ विनिर्मितौ अभिजिद् विश्वजित् चैव माप्तोर्यामो महाक्रतुः प्राचीमहोत्रे ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचीन्तो ब्रह्मणे दक्षिणां दिशम् उद्गात्रे वै तथोदीचीं दक्षिणेशा विनिर्मिता हयमेधे महायज्ञे स्वयंभोर्विहिते पुरा क्रतुं समाप्यतु तथा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरान्तां क्रतुवर्धनः ऋत्विजश्चाब्रुवन् सर्वे राजानङ्गतकल्मषं भवानेव महीं कृत्स्नमेको रक्षितुमर्हति न भूम्या कार्यमस्माकं न हि शक्ता स्म पालने रता स्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रयं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्छ नरश्रेष्ठधरण्या न प्रयोजनम् एवमुक्तो नरपतिर्ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दशतेभ्यो ददौ नृप दशकोटिसुवर्णस्य राजतस्य चतुर्गुणं ऋत्विजस्तु ततः सर्वे प्रददुःसहिता वसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्यूचुर्मुदिता भृशं ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसङ्ख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमं कस्मेचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु नृपतिः द्विजेषु द्विजवत्सलः प्रणाममकरोत्तेषां हर्षपर्याकुलेक्षणः तस्य शिशोऽथ विधिवत् ब्राह्मणैः समुदाहृताः उदारस्य नृवीरस्य धरण्यां प्रणतस्य च ततः प्रीतमना राजा प्राप्य यज्ञमुनुत्तमं पापापहं स्वर्णयनं दुष्करं पार्थिवर्षभैः ततो ब्रवीदृशशृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं त्वं तु कर्तुमर्हसि सुव्रता तथेति च स राजानमुवाच द्विजसत्तमः भविष्यन्ति सुता राजंश्चत्वारस्ते कुलोद्वहाः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये श्रीमद्बालकाण्डे अश्वमेधो नाम 14 सर्गः।